अस्तु, सर्वेभ्यो नमो नमः। ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः मा गृधः कस्य स्विद्धनम्। हरि ओम तत्सत्। इदानीं पुनः लघुसिद्धान्तकौमुद्याः अच्सन्धिप्रकरणे वयं सर्वे यामः। भवतां सर्वेषां हार्दम् अभिनन्दनानि। ह्यः लोपः शाकल्यस्य साकल्यऋषेः स्मरणं पाणिनिना कृतम्। तो पाणिनीयव्याकरणे आचार्य पाणिनिना सर्वेषां समादरः, समरसतायाः भावः दिग्दर्शितः। दिग्दर्शनमपि जायते, वयम् अनुभवामः। इदानीम् अस्ति प्रक्रियायां हर इह इति पदसिद्धिः अथवा अत्र संधि विषये किमस्ति इति चिन्तनीयम्। हर इह, अत्र किमस्ति? हरे इह। अत्र किमस्ति? एचो अयवायावा इति सूत्रेण, यतोहि साक्षादेव अर्थः अस्ति अचि परतः। एच स्थाने क्रमात् अयादयः स्युः, अये औ आये औ इत्यादयः। अस्तु, हरे इह अत्रापि अच् परे अस्ति एव। तो अचि परतः यः हरे रेफोत्तरवर्ती एकारः, तत् स्थाने अ इति आदेशः। तो अय आदेशे कृते सति हर इति रेफान्तः जातः। अय इति अकारः रेफेण सम्मिलितः अस्ति, तथा जातं हरय इह। अत्र यकारान्तम् अस्ति, य हल् अस्ति। तत्र हल् इति यः इति हल् वर्णस्य किं भवति? तत्र सूत्रमस्ति लोपः साकल्यस्य। तो अवर्णपूर्वयोः अकारात् परम् अर्थात अ अस्ति पूर्वे यस्य तादृक् यकारः वकारः, तस्य लोपः भवति असि परतः। अस् प्रत्याहारी वर्ण यदि पश्चात् भवति तो असि परतः भवति। ऐ उण ए औं, ऐ उण रि ऋक ए औं ऐ औच हय वरट लण यमंगणनम झभञ घढ धस जब गड दस। जबगड दस इति सकार पर्यन्तम् असि प्रत्याहारः अस्ति। अतः अस्मिन् प्रत्याहारे यः इह इत्यस्य इति पदस्य इकारः सः अस् प्रत्ययवर्ती अस्ति। अतः असि परतः यकारस्य लोपः वा विकल्पेन भवति। लोपः वा, यतोहि साकल्यस्य मतमस्ति, सर्वेषां नास्ति। यत्र सर्वेषां भवति तत्र उक्तमस्ति हलि सर्वेषां निरापदं। परमत्र साकल्यस्य साकल्यमतानुसारमस्ति, अतः विकल्पेन भवति इति ध्यानम् इति अवधानं भवतां भवेत्। तो हरय इह, यकारस्य लोपे कृते सति भवति किं? हर इह। अत्र एवं चिन्तनम् आगच्छति, यदि अत्र हर इत्यत्र अस्ति अकारः, अनन्तरम् इह इत्यत्र इकारः, तर्हि अत्र कथं न आद्गुणः इति सूत्रेण गुणः भवेत्? हरेः इति भवितव्यम्। हरेः, परं तथा नास्ति। कथं न? अत्र आगतं सूत्रं लोपः साकल्यस्य इति सूत्रमस्ति।
पाणिनी अष्टाध्याय्याः अष्टमध्यायस्य तृतीयपादस्य एकोनविंशतितमम् इदं सूत्रम्। तो और आद्गुणः इति सूत्रं षष्ठाध्यायस्य अस्ति। तो षष्ठाध्यायस्य अर्थात षष्ठ में अध्याये प्रथम पाद 87तमः श्लोकः, 87तमं सूत्रम्। तो तत्र किमस्ति? अत्र कश्चन नियमः वर्तते पाणिनेः। तत् सूत्रं किमस्ति? तद्विधायकं सूत्रं, नियमनिर्धारकं सूत्रमस्ति पूर्वत्रा सिद्धम्। पूर्वत्र इति एकं पदम्, असिद्धम् इति द्वितीयं पदम्। पूर्वस्मिन् इति पूर्वत्र, न सिद्धम् इति असिद्धम्। तो पूर्वत् सपाद सप्ताध्यायीं प्रति त्रिपाद्य सिद्धाः, त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धम्। सामान्यः नियमः अस्ति। सपाद सप्ताह पाणिनेः अष्टाध्यायी मन्ये सर्वे जानन्ति एव, द्विधा विभज्यते। तत्र एकत्र तु अस्ति सपाद सप्ताध्यायी, अर्थात सप्तम अध्यायस्य संपूर्ण सप्तम अध्यायाः अनन्तरम् अष्टमध्यायस्य प्रथमः पादः इति सपादि, सवासात् अध्याये इति सपाद सप्ताध्यायी इति कथ्यते। तो द्विधा विभागः भवति। सामान्येन शास्त्रनिमित्तं टेक्निकल टर्मिनोलॉजी अस्ति सपाद सप्ताध्यायी, तकनीकी शब्दावली अत्र प्रयुज्यते। सपाद सप्ताध्यायी इति युक्ते अष्टमाध्यायस्य प्रथमपादपर्यन्तं यः भागः सः सपाद सप्ताध्यायी इति उच्यते। अनन्तरम् अष्टमाध्यायस्य द्वितीयः पादः, तृतीयः पादः, चतुर्थः पादः, तत्र त्रिपादी इति उच्यते। त्रयः पादाः इति त्रिपादी। तो त्रयः पादा यत्र ते त्रिपादयः। तो त्रिपाद्यन्तर्गतानि सूत्राणि भिन्नानि और सपाद सप्ताध्याय्यां यानि सूत्राणि समागतानि तानि भिन्नानि। तत्र पूर्वापरभावः उच्यते। अतः अत्र एवम् अस्माकं ज्ञानं भवेत्, एवम् अस्माकं संज्ञानम् अस्माकं मनसि एवं निर्धारणा भवेत् यत् सपाद सप्ताध्याय्यान्तर्गतानि यानि सूत्राणि तानि भिन्नानि, त्रिपादी अंतर्गतानि यानि सूत्राणि तानि भिन्नानि। अतः अत्र एवं चिन्तनीयं सपाद सप्ताध्यायीं प्रति भागद्वयमस्ति, पार्टी 2। तो पार्टी 2 अर्थात भागद्वयं, तो पूर्वं प्रति परं शास्त्रम्। तो तत्र पूर्वं यदस्ति, प्राक्तनं यदस्ति, तत्र सपाद सप्ताध्यायी, और ते अपराणि यानि सूत्राणि तानि त्रिपादी। तो सपाद सप्ताध्यायीं प्रति त्रिपाद्य सिद्धाः। सपाद सप्ताध्याय्यां यानि सूत्राणि आगतानि तानि सूत्राणि यत्किमपि कार्याणि कुर्वन्ति तत्र कार्यार्थं येषां तत्र प्रवृत्तिः भवति तत्र तेषां कार्यकरणकाले यदा ते कार्यं कुर्वन्ति तस्मिन् काले त्रिपाद्यान्तर्गतानि यानि सूत्राणि तत्कृतानि यानि कार्याणि तानि सर्वाणि असिद्धानि भवन्ति। अर्थात सपाद सप्ताध्यायां यानि सूत्राणि ते त्रिपाद्यन्तर्गतानि यानि सूत्राणि तत्कृतानि कार्याणि न पश्यन्ति। अत्र समाजानुगुणं चिन्तनं भवेत्। यथा कश्चन आत्मनः पुत्रनिमित्तं किमपि क्रेतुं गच्छति, सः तदानीं भवतु नाम बौद्धिकं तु सर्वं भवति, बुद्धौ तु
खपुष्पमपि भवति, बन्ध्यापुत्रमपि भवति, तो तत्र किमपि भवितुमर्हति। परं कदाचित् चिन्तनम् आगच्छेत् यत् पौत्राणां चिन्तनं भवेत्, तदर्थम् ईदृक् वस्तु, तस्मिन् अयं वर्णः, तस्य चालनं कथम् इत्यादि चिन्तनं न भवति। तत्र पौत्राः प्रपौत्राः नागच्छन्ति मध्ये, यदि बुद्धौ आगच्छन्ति, परं वस्तुतः वास्तविकं तु पुत्रनिमित्तम् अहं गतवान्, वयं पुत्रनिमित्तं किमपि क्रेतुं गतवन्तः। तत्र पौत्रादयः, इदानीं पुत्रः एव लघु अस्ति चेत् तस्य इदानीं विवाहसंस्कारादिकं किमपि न जातं, तत्र वयं किमपि चिन्तनं कर्तुं न शक्नुमः। कदाचित् आगच्छति अपि चेत्, परं कार्यं तु अस्माकं पुत्रनिमित्तं किमपि स्वीकर्तुं वयं गतवन्तः, तदनुगुणमेव कुर्मः। पौत्रनिमित्तं कथं स्यूतादिकम् अथवा तेषां निमित्तं पुस्तकादिकं, ज्ञानवर्धनार्थकं यत्किमपि सुखसुविधासम्पन्ननिमित्तार्थम् अथवा यत्किमपि वस्तु क्रेतुं वयं गतवन्तः, तत्र पुत्रनिमित्तं गतवन्तः, पुत्रनिमित्तमेव क्रेष्यामः, न तु पौत्र प्रपौत्रादिनिमित्तम्। अतः पूर्वं प्रति परं शास्त्रम् असिद्धम्। साम्प्रतं या स्थितिः अस्ति तदनुगुणमेव तात्कालिकं यत् चिन्तनं, तदेव चिन्तनम् अत्र उपस्थाप्यते आचार्यपाणिनिना। पूर्वत्रासिद्धम्, पूर्वं प्रति परं शास्त्रम् असिद्धम्। यदा षष्ठाध्यायस्य लेखनं प्रचलति स्म, तदा लोपस्साकल्यस्य इति अष्टमाध्यायस्य तृतीयपादस्य सूत्रमेव नागतमासीत्। तर्हि अनेन प्रकारेण तो असिद्धमेव भवति। अतः तदनुगुणम् अत्र यकारलोपः वकारलोपः असिद्धः एव, सः तु आगत्य एवं भवितुमपि नार्हति। अत्र तात्पर्यमिदमेव अस्ति, यदि यत् पूर्वं प्रति परं शास्त्रम् असिद्धम्, त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धम्, अर्थात् तत्र लोपः साकल्यस्य इति सूत्रेण यकारलोपः विकल्पेन भवति। तो अत्र अवर्णपूर्वयोः पदान्तयोः यवयोः लोपः वा स्यात् असि परतः, तो विकल्पेन भवति। अतः यदा आद्गुणः इति सूत्रम्, अत्र सूत्रस्य प्रवृत्तिनिमित्तं वयं गच्छामः, तदा किं भवति? तत्कार्यं तेन कृतं कार्यं न पश्यति। लोपः साकल्यस्य इति सूत्रेण यत् कार्यं कृतं, यालोपकार्यं, तत्र यालोपं न पश्यति आद्गुणः। यदि आद्गुणः यलोपं न पश्यति, तर्हि कथं गुणप्राप्तिः? आद्गुणः यदा आगच्छति सः तु यकारं पश्यति, यतोहि तस्य दृष्टौ लोपः साकल्यस्य इति नास्ति, असिद्धमेव, सिद्धमेव नास्ति, तस्य उत्पत्तिः एव नास्ति। अतः उत्पत्ति यस्य विषये अस्ति, सः तस्य संज्ञाने एव नास्ति। अतः यतोहि एतत् कार्यं केन कृतं? एचो अयवायावा इति सूत्रेण अयादेशः कृतः। एचो अयवायावः कुत्रत्यम् अस्ति इत्यपि चिन्तनीयम्। एचो अयवायावापि षष्ठाध्यायस्य षष्ठमे अध्याये एचो अयवायावः 6:1:78 इति अस्ति, और आद्गुणः इत्यत्र इति अस्ति 6:1:87। तो आद्गुणः एचो अयवायावः इति सूत्रं तु पश्यति, यतोहि तदपेक्षया अयं ज्येष्ठः पूर्वतनः। और किमस्ति? लोपः साकल्यस्य इति बहु अपरं निर्मितम् एतत् सूत्रम्। अतः आद्गुणः यदा आगच्छति, यदि कथयति, यदि मनसि एवं भवति यत् कश्चन, वयं तु इदानीं चिन्तनं कुर्मः, तत्तु बहु पूर्वं,
पाणिनिना यदा तत्र निर्माणं कृतं व्याकरणशास्त्रस्य पाणिनि अष्टाध्याय्याः, तदानीं तथा का स्थितिः अस्ति? अस्माकं तु अत्र चिन्तनमस्ति, चिन्तनं कुर्मः वयं यत् एवं कथं न भवति। तो परम वास्तविकता तात्विकम् एतावदेव अस्ति यत् अस्माकं यदा वयम् आपणं गच्छामः पुत्रनिमित्तं, पुत्र एव लघु, तर्हि तदर्थं तत्र पौत्र प्रपौत्र विषये, पौत्री प्रपौत्री विषये अस्माकं चिन्तनं कथं भवितुमर्हति? न भवितुमर्हति। पुत्रनिमित्तमेव वयं किमपि यत्किमपि साम्प्रतम् अस्ति जैसी आज डिजाइन है उसके अनुरूप लाके हम रखते हैं अपनी संतति के लिए। वो तो नहीं सोच सकते हैं। तथैव अत्रापि अस्ति आद्गुणः यदा वयम् इच्छामः, यदा आद्गुणः तत्र कथं न कृतवान् गुण, इदानीं चिन्तनमस्ति। परम् आद्गुणः यदा आगमिष्यति तद्दृष्टौ येचो एवायावैव अस्ति, लोपसाकल्यस् इति सूत्रं नास्ति। अतः अत्र गुण प्रवृत्तिः न, गुणकार्यं न, पूर्वपरयोः गुण एकादेशस्य संभावना न, तथा अत्र न कृतम्। अतः हर इह अत्र किं जातम्? हर इह इत्यत्र हरे इह हर अय इह यकार लोपे कृते हर इह भिन्नमेव अस्ति, गुण नास्ति। और यदा यकारस्य लोपः न भविष्यति तदा किं भविष्यति? यकारेण सह इकार संबद्धा भविष्यति, संयोगः भविष्यति। तो हर इह यकारस्य उपरि मात्रा आगमिष्यति। अनेनैव प्रकारेण विष्ण इह और विष्णवः इत्यनयोः अपि सिद्धिः भवति। अत्रापि तथैव प्रवृत्तिः अस्ति। अनेन प्रकारेण अग्रे वयं यामः वृद्धिरादै। भगवता पाणिनिना अष्टाध्याय्याम् आदावेव इदं सूत्रं स्पष्टितं, लिखितं, स्मृतं वृद्धिरादैच्। वृद्धिरादैच् अत्रापि तथैव अस्ति, चिन्तनीयमस्ति। वृद्धिः आत् ऐच् यथा अस्ति न, स्मरणमस्ति। अदेङ् गुणः अत् एङ्, अत्रापि तपरकरणमस्ति। वृद्धिः आत् ऐच्, वृद्धिः आदैच्। वृद्धि इति एकं पदम्, आत् इति द्वितीयं पदम्, ऐच् इति तृतीयं पदम्। तो वृद्धिरादैच् अर्थात वृद्धि संज्ञा विधायकम् एतत् सूत्रम्। वृद्धि संज्ञा भवति केन? वृद्धिरादैच् इति सूत्रेण। वृद्धिरादैच्, तो आदैच् केषां भवति? ऐच्, ए ओ ऐ औ। ऐच् प्रत्याहारे वर्णद्वयं तथा एङ् प्रत्याहारे चत्वारि वर्णाः। ऐच् प्रत्याहारे वर्णद्वयम् ऐ औ। तत्र किं? तपरकरणम् अस्ति। अतः समकालिकं यदा यस्य वर्णस्य यथा उच्चारणं यथा निवेशः तस्यैव बोधः भविष्यति। अतः अत्र वृद्धिरादैच् आत्, अत्रापि तकारात् परं तकारात् पूर्वं यः वर्णः सः तात्कालिक यदा यथा उच्चारणं तस्यैव बोधकः भविष्यति। अतः वृद्धिरादैच्। अत्र आत् ऐच्, आ इति दीर्घ अकारः स्वीक्रियते। आ इत्यस्यैव ग्रहणं भविष्यति, ह्रस्वकारस्य ग्रहणं न भविष्यति। तदनुगुणमेव ऐच् ऐ औ इति वर्णद्वयमेव स्वीक्रियते। अनेन प्रकारेण आ ऐ औ इत्येतेषां त्रयाणां वर्णानां वृद्धिसंज्ञा भवति इति नियमः जातः। अनन्तरं सूत्रम् आगच्छति वृद्धिरेचि। अब किमर्थम? या संज्ञा सा फलवती। परमात्मा की सृष्टि में जिसको जन्म दिया है, 84 लाख योनि जो बनाई हैं, हर एक का अपना अपना लक्ष्य है, हर एक का अपना अपना उद्देश्य है।
और सबको यथा कालम यथा समयम तत्र परमात्मा जन्म ददाति। तथा च यथा कालम यथा समयम यथा जन्म ददाति तदनुगुणं सर्वेभ्यः कार्यमपि ददाति। कस्य किं कार्यं पश्यन्तु, परस्परं सहयोगनिमित्तमेव सृष्टिः क्रियते। परस्परं सहयोग कृते भोजनमपि भवतु, तथापि सहयोगः कः कस्य कृते भोजनं, परं प्रकृतेः संरक्षणनिमित्तमपि मीनानां जलप्रदूषणं कथं दूरी भवेत् इति मीनानां लक्ष्यम् अस्ति, मकराणां लक्ष्यम् अस्ति, तत्र कच्छपानां लक्ष्यम् अस्ति। अस्माकं तत्र सर्वत्रैव सर्वे जन्तवः प्रकृतिसंरक्षकाः एव। परं मानवः अधुना लोभवशात् मोहवशात् यत्किमपि करोति तत्सर्वं प्रकृत्युच्छेदनमेव संजायते। जीवाः कदापि न कुर्वन्ति प्रकृत्युच्छेदनं। केवलं 84,48,00,000 यत् निर्धारणमस्ति तेषु एकः एव मानवः जीवः तादृक् अस्ति यः प्रकृत्युच्छेदनं उत्साहपूर्वकम् अधिकारपूर्वकं करोति इति अस्माकं चिन्तायाः विषयः। अतः पाणिनेः यथा अस्ति न चिन्तनं तत् अद्भुतमेव अस्ति। तो वृद्धिसंज्ञा विधायकं सूत्रमस्ति और वृद्धिसंज्ञायाः किं लक्ष्यं, तेषामपि या वृद्धि संबन्धिनी सृष्टि तेषामपि लक्ष्यं किमपि भिन्नमेव अस्ति। या संज्ञा सा फलवती। वृद्धिसंज्ञाया फलं पश्यन्तु भवन्तः, वृद्धिरेचि आदेचि परे वृद्धिरेकादेशः स्यात्। आत् एचि अर्थात तत्र पश्यन्तु एकवारम्, अपर्णादच् गुण कुत्र आसीत्? गुण संज्ञा अर्थात गुण संधि निमित्तं यत् सूत्रम् आद्गुणः तस्य अर्थः आसीत् अवर्णात् अच परे, अवर्णादचि। और वृद्धि संज्ञायां किमस्ति? वृद्धिरेचि इति अत्र अस्ति आदेचि, आदेचि आकारात् एचि भिन्नायते। अत्र चत्वारः एव वर्णाः परतः, अर्थात सामान्यतया गुणसन्धेः बाधकम् अस्ति वृद्धिसन्धिः, बाधिका अस्ति। वृद्धिसन्धि बाधनं करोति, तत्र विरामः भवति, तत्र किमपि संकोचः संजायते। गुण भवति अच परता, प्राप्तिः गुणस्य प्राप्ति अच परता। परम अचसु यदि एच परतः भवति, पूर्वम् आ भवति, तत्र भिन्नम् अस्ति। तत्र तो अवर्णाद् उक्तं, तत्र अह्रस्व भवेत्, दीर्घ भवेत्, किमपि भवेत्, तथा नास्ति। परम अत्र अस्ति अत्र उक्तम् आदेचि परे वृद्धिरेका स्यात्। तो अवर्णात् परे वृद्धिरेकादेशः भवति। अत्र एच् इति संयोगः संकोचः कृतः। अत्र अच्सु एच् भिन्न भिद्यते, एच् पृथक् भवति। अर्थात् एच् परितः यदि एच् सन्ति, एचादयः सन्ति, ए ओ ऐ औ इति सन्ति चत्वारः वर्णाः, तर्हि तत्र गुणः न भविष्यति, वृद्धिः भविष्यति। पश्यन्तु एकवारम् अत्र, तत्रापि अवर्णादस्ति, तत्रापि अवर्णादस्ति। परम् एच् परितः, एच् परतः यदि एच् वर्णाः सन्ति, एच् प्रत्याहारे ये वर्णाः ते सन्ति, तर्हि वृद्धिः भविष्यति। अच् प्रत्याहारे यदा भवति तत्र गुण निवेशः आसीत्, गुणकथनम् आसीत्। परम् अच् यथा पञ्चवर्णाः तत्र पृथक् कृताः,
आ इ उ री लृ अत्रैव गुण भविष्यति। ए ओ ऐ औ यदि आगच्छति चेत् वृद्धिरेचि आगमिष्यति। अत्र गुणापवादः। अत्र उक्तमपि आदेचि परे वृद्धिरेकादेशः स्यात् गुणापवादः। गुणसन्धेः अपवादसूत्रम्। कृष्णैकत्वम् पश्यन्तु। कृष्णः कृष्ण जमा एकत्वम्। कृष्ण जमा एकत्वं पूर्वम् आ अस्ति। अच्छा पश्यन्तु एकवारम्। अत्रापि एकादेशः अस्ति। आदेशः यथा उक्तमासीत् न, सन्धि सन्धेः स्वरूपं सन्धेः फलं किम्? आदेशः, आगमः, लोपः, प्रकृतिभावः। चतुर्धा विभज्यन्ते सन्धयः। संधयः चतुर्धा विभज्यन्ते। तो चार प्रकार से उनके फल हैं। एक आगम, आदेश, लोप और प्रकृति भाव। तो अत्रापि आदेशः एव अस्ति। पूर्व परयोः वृद्धिरेकादेशः। तो वृद्धिरेकादेशः कृष्ण जमा एकत्वं। सामान्यतया अत्र आद्गुणः इति सूत्रेण गुणस्य प्रवृत्ति जायते। यतोहि तत्र अर्थः सामान्यतया अस्ति। अवर्णात् परे अच यदि भवति अच्सु ए अपि आगच्छति। परम् अत्र यदा आद्गुणा इति सूत्रस्य प्रवृत्तिः आद्गुणा इति सूत्रेण गुणस्य प्राप्ति भवति, समनन्तरमेव तत्कालमेव वृद्धिरेचि इति आगत्य कथयति यत् एकार यदि भवति, यानी एच इति भवन्ति चेत् वृद्धि भविष्यति। गुणस्य प्रवृत्तिः न भविष्यति। अतः कृष्ण जमा एकत्वम्। अकार एकारयोः स्थाने ऐकारस्य विधानं जातम्। यतोहि वृद्धि संज्ञा भवद्भिः श्रुता पठिता च। अत्र अस्ति वृद्धिः तदनुगुणमेव चिन्तनीयम्। ऐति एव कथं? वृद्धि आ ए आ ऐ औ इति वृद्धि संज्ञकवर्णाः। तर्हि ऐ इति एव कथम्? ऐ इति कथम्? औ कथं न जातम्? आ कथं न जातम्? आ ऐ औ इति। तर्हि अत्र चिन्तनीयं स्थानकृतप्रमाणम्। तत्र स्थानतान्तर्यम्। अत्र चिन्तनीयम् अकारस्य कंठस्थानम्। एकारस्य कंठोष्ठम्। तो आ और ए इत्यनयोः स्थाने कः वर्णः कः आदेशः भवेत्? यः कंठोष्ठस्थानीयः भवेत्। तो एदैतो कंठोष्ठम्। ए और ऐ इत्यनयोः अपि कंठोष्ठम् अस्ति। अतः अकार एकारयोः स्थाने ऐकारः संजातः। ऐकार वृत्तिः संजाता। तो कृष्णैकत्वम् इति जातम्। अनेनैव प्रकारेण गंगौघः, गंगायाम् ओघः प्रवाहः। तो गंगायाम् ओघः प्रवाहः। तो कथम् ओघः प्रवाहः? तो गंगायाम् ओघः, गंगा ओघः, गंगा ओघः। अत्र आकार अकारात् परम् ओघः अस्ति। गंगायाम् आ और ओघ इत्यस्य ओ इत्यनयोः स्थाने यद्यपि आद्गुणा इति सूत्रेण गुणस्य प्राप्ति अस्ति, तं प्रबाध्य वृद्धिरेचि इति सूत्रेण वृद्धिः। ये आकारस्य स्थानं कंठस्थानम्, ओकारस्य स्थानं कंठतालु। ओदौ तो कंठतालु। तो ओ और औ का कंठतालु है। तो कंठतालु स्थान सदृशः अयम। तो तदनुगुणम् आ और औ, आ ओ इत्यनयोः स्थाने औ इति वृद्धि संजाता। अतः रूप सिद्धि जाता गंगौघ। अनेनैव प्रकारेण देवैश्वर्यं कृष्ण उत्कंठ्यम्। अनेन प्रकारेण अत्रापि वृद्धिः संजाता। अत्र एवमेव चिन्तनीयं गुणस्य प्राप्तिः अस्ति। गुणसन्धि प्राप्तायां
सत्याम् अत्र अनन्तरं वृद्धिः जायते। अनेनैव प्रकारेण सूत्रम् आगतम्। एत्येधत्यूट्सु एत्येधत्यूट्सु अवर्णादेजाद्यो रेत्यो धत्यो रूढी च परे वृद्धिरेकादेशः स्यात् उपैति उपएति। अत्र किमस्ति? उपजमा एति। अत्र अवर्णात् एजादि एति एधति और ऊठी च परे वृद्धि एकादेश स्यात्। अवर्णात् एजाद्योः एति एधति ऊठी च परतः। तो अत्र उपएति एवम् अस्ति। उपएति अत्रापि एवमेव वृद्धिरेचि इत्यनेनापि परम् एजे एत्येधत्यूट्सु एति एधति और ऊट्सु साक्षादेव उच्यते। अवर्णादेजाद्योः एत्येधत्यो रूढी च परे वृद्धिरेकादेशः स्यात्। एति एधति ऊट्सु सामान्यतया सूत्रे स्पष्टमेव अस्ति। अवर्णात् परं यदि एजादि एज् प्रत्याहारादि के शब्दाः तत्र एति एधति ऊठी इति परतः वृद्धिरेकादेशः भवति। अतः उपैति उपएति एति अस्ति। यद्यपि अत्र वृद्धिरेचि इत्यनेनापि सम्भाव्यते, परं विशिष्टरूपेण सूत्रं निर्मितम्। अतः एति परतः तत्र वृद्धि कृते सति उपैति उपएति। अत्रापि उपैधते उपएधते उपएधते अत्रापि वृद्धिसन्धि उपैधते। पृष्ठौघः पृष्ठजमा ऊहः ऊठी। तो पृष्ठजमा ऊहः अत्रापि वृद्धिसन्धि कृते औपृष्ठौघः। एजाद्योः किम्? अत्र एवं प्रश्नः समागच्छति समापतितः। अत्र सूत्रे एजादि कथं? साक्षादेव यदि तत्र शब्दनिवेशः एव करणीयः अस्ति न, एति एधति और ऊठी, तर्हि एजाद्यो इति किमर्थम्? किमर्थं पठितम्? एजादि इति एव तदर्थं पठितम्। उपइतः उपइतः इति अस्ति। अत्र न जातं। कथं न जातं? मा भवान् प्रेदिधत् प्रइदिधत्। अत्र गुणः गुणस्य प्रवृत्तिः गुण एव संजाता, वृद्धि नास्ति। यतोहि अत्र एजादिः नास्ति। ए ओ ऐ औ इति आदिः नास्ति। उपइतः मा भवान् प्रइदिधत्, अत्र एजादि नास्ति। यदि एजादि इति न उच्यते चेत् अत्रापि भवितुं शक्यते। अत्र वार्तिकमपि अस्ति। अक्षादुहिन्यासमुपसंख्यानम् अक्षादुहिन्यामुपसंख्यानम् अक्षादुहिन्यामुपसंख्यानम्। तो अक्षादुहिन्याम् उपसंख्यानम् अक्षौहिणीशेना। अत्र अस्ति अक्षौहिणीशेना। अक्षौहिणीशेना महाभारते यथा वर्णिता सा सेना वस्तुतः बहु बृहत्तमा सेना सर्वैरेव स्वीकृता। अत्र अक्षात् तो अक्ष शब्द से उहिनी शब्द परे हो तो पूर्व पर के स्थान में वृद्धि एकादेश होता है। अत्रापि एकादेश एव अस्ति। अक्षात् उहिन्याम्, अक्ष शब्द से उहिनी शब्द परे हो और वो पूर्व के, तो यहाँ पर वृद्धि एकादेश होता है। तो यहाँ अक्ष उहिनी है। अत्र किमस्ति? अक्ष उहिनी। अत्र सामान्यतया किं भवति? आदिगुण इति सूत्रस्य प्रवृत्ति अस्ति। अवर्णात् अचि परतः गुणरूपेकादेश अक्षौहिणी इति सिद्धि भवितुमर्हति स्म। परम् अत्र अभीष्टं किमस्ति? अक्षौहिणी। अतः अक्षादुहिन्याम् उपसंख्यानम् अक्षादुहिन्याम् उपसंख्यानम्। अक्षात्
ऊहिन्याम् अक्षात् ऊहिन्याम् उपसंख्यानम् एतम् अस्ति उपसंख्यानम्। तो अक्ष शब्दात् अक्षात् ऊहिन्याम् अक्षादूहिन्याम् उपसंख्यानम् अक्षादूहिन्याम् उपसंख्यानम् इति सूत्रम् अस्ति। अक्ष शब्दात् ऊहिनी शब्द परे रहते उपसंख्यानम् अर्थात यत्र एवम् अस्ति तत्र वृद्धिरेकादेशस्य कथनं कृतम्। तो अक्षौहिणी अक्ष जमा ऊहिनी अत्र गुणस्य प्राप्ति आसीत् तं प्रपाद्य अक्षादूहिन्या अक्षादूहिन्याम् उपसंख्यानम् इति सूत्रस्य प्रवृत्ति संजाता। अनेन पूर्वपरयोस्थाने औकार वृद्धिः संजाता अक्षौहिणी। तो अत्र किमस्ति औ उ इत्यस्य ओस्य स्थानं। तो अत्र अक्षौहिणी इत्यस्य सामान्य निर्देश एव अत्र कृता। यतोहि अत्र तो अभीष्टम् आसीत् न ऊहिनी शब्द। यदि वयं यत्र तत्र प्रमाण निमित्तं गच्छामः अत्रापि तथा परिगणनं कुर्मश्चेत् अक्षादूहिन्याम् उपसंख्यानम् इति वार्तिकस्य व्यर्थापत्ति भवितुमर्हति। अतः एतत्तु साक्षादेव अस्ति, केवलम् ऊहिनी शब्दपरतः एव अस्य कार्यम्, अन्यत्र किमपि नास्ति, एकमेव कार्यम् अस्ति। अतः अस्य आदरः भवतु तावत्। तो अक्षौहिणी इति सिद्ध्यति सिद्धम् अनेनैव प्रादुहोढोढ्येशैष्येषु प्रात् प्र उपसर्गात् परम् किं भवति? ऊह ऊढ ओढ एष और ऐस्य यदि एते परतः भवन्ति चेत् प्र उपसर्गतः तर्हि तत्रापि वृद्धि एकादेशः भवति। किमस्ति तत्र? प्राउपसर्गपूर्वकम् ऊहः। तो प्राउपसर्गपूर्वकम् ऊहः, प्राउपसर्गपूर्वकम् ऊढः, प्राउपसर्गपूर्वकम् ऊढिः, प्राउपसर्गपूर्वकम् एषः, प्राउपसर्गपूर्वकम् ऐष्यः एष्यः, प्राउपसर्गपूर्वकम् ऊहः ऊढः ऊढिः इत्यादयः यदि भवन्ति तर्हि तत्र वृद्धिः भवति। अत्र एवं चिन्तनीयम्। अत्र तथा यद्यपि अक्षौहिणी इति सेनायाः महाभारते बहुवर्णनमस्ति, तथापि अत्रापि पाणिनिनापि अस्य उदाहरणः अनेन प्रकारेण स्वीकृतः। तत्र तो उक्तमपि न। अक्षौहिणी विषये वयं चिन्तयामश्चेत् अक्षौहिण्या प्रमाणं तु खाङ्गाष्टैकद्विकैर्गजैः रथैरेतैर्हयैस्त्रिघ्नैः पंचघ्नैश्च पदातिभिः। अर्थात अक्षौहिणी सेना का परिमाण है कि उनमें 21,870 हाथी हों और इतने ही रथ भी तथा इसके 3 गुने घोड़े और 5 गुने पैदल सिपाही होने चाहिए। तो इस प्रकार से यदि हाथी जिसमें 21,870, रथ 21,870 और घोड़े 65,610, पैदल आप ये देखिए पैदल 1,09,350। तो इस प्रकार से 2,18,700 ये अक्षौहिणी सेना का प्रमाण बताया गया है। तो इस प्रकार अक्षौहिणी चतुरंगिणी सेना होती है और उसमें 2,18,700 हाथी, रथ, घोड़े और पैदल सिपाही होते हैं। तो अक्षौहिण्याः प्रमाणं तु खाङ्गाष्टैकद्विकैर्गजैः
रथैरेतैर्हयैस्त्रिघ्नैः पञ्चघ्नैश्च पदातिभिः अनेन प्रकारेण अक्षौहिणीसेनायाः वर्णनम् अत्र विहितमस्ति। तो अनेनैव प्रकारेण अत्रापि वर्णनं क्रियते यत् प्रौहः प्रौह प्रादुहोढोढ्ये शैष्येषु अर्थात प्रौहः प्रौह इति पदस्य कः उत्कर्ष तर्क प्रौहः प्रकृष्ट जो तर्क से अपनी बात को रखने वाला उसे हम प्रौहः कहते हैं। अप्र है ऊह है, यहाँ गुण की प्राप्ति थी। अत्र गुण आद्गुणः इति सूत्रेण गुणस्य प्रवृत्ति आसीत्, परम अत्र सूत्रमागतं वार्तिकं प्रादुहोढोढ्ये शैष्येषु अनेन वृद्धि कृते सति प्रौढ इति रूपस्य सिद्धि भवति। अनेनैव प्रकारेण प्रौढः प्रौढ बढ़ा हुआ अर्थात ज्येष्ठः। अनेनैव प्रकारेण प्रौढः प्रौढिः प्रौढता अवस्था अवस्थया प्रौढ प्रौढता। प्रएषः प्रैषः प्रैषः प्रेरणा प्रेरणादायकः। प्रएध्यः प्रैष्यः प्रऐष्यः प्रैष्यः नौकर सहायकः सुख सहायकः सेवकः। अनेनैव प्रकारेण प्रऊहः प्रौढः और प्रौढी एतेषामपि आद्गुणः इति सूत्रेण यद्यपि अत्र सर्वत्रैव गुणस्य प्रवृत्ति आसीत्, परम एवं न अत्र विशेषरूपेण सर्वेषां तत्र निषेधं कृत्वा प्रादुहोढोढ्ये शैष्येषु अनेन वार्तिकेन सर्वत्रैव वृद्धि संजाता। अनेनैव प्रकारेण ऋते च तृतीया समासे सुखेन ऋतः सुखार्तः सुखेन ऋतः। तो सुखेन ऋतः सुखार्तः सुख से प्राप्त हुआ अर्थात अत्यंत सुखी व्यक्ति। सुखेन ऋत इति विग्रहः तृतीया समासेन सुख ऋतः अत्र ऋते च तृतीया समासे इति वार्तिकेन सुखेन ऋतः। तो सुख ऋतः अत्र खकारोत्तरवर्ती किमस्ति? खकारोत्तरवर्ती अकारः अवर्णः अस्ति, अस्मात् परम् अस्ति ऋतः इत्यस्य रि। अतः अत्र किं भविष्यति? अत्र गुण भविष्यति। आद्गुण इति गुण तत्र उरण रपरा इति सूत्र सहयोगेन रपरो भूत्वा भवितुमर्हति सुखार्थ सुख ऋत अर गुण भवितुमर्हति। परम प्रवृत्ति अस्ति, परम तम प्रबाध्य अनेन ऋतेन च तृतीया समासे इति सूत्रेण वृद्धि कृते सति यथा गुण रपरः भवति तथैव वृद्धि अपि रपरा। तो आर भविष्यति सुखेन सुखेन सुख ऋतः। तो अत्र और रि इत्यनयोः यदि वृद्धि वयं कुर्मः चेत् आ भविष्यति और रपरो भूत्वा भविष्यति। अत्र रि अस्ति तो आर तो सुखार्तः इति रूपसिद्धिः। तृतीये इति किं कहते हैं? अत्र तृतीया समासः इति कथं? ऋतेन तृतीये इति किं? ये तृतीया समास की बात क्यों कही? ये कह रहे हैं तृतीया वैसे भी करते थे सूत्र था, तो तृतीया समासे अत्र तृतीया कथं? ऋते च समासे इत्यपि कथितुं शक्नुमः। किमर्थं तृतीया इति सन्निवेशः? तो तृतीया समास में ही वृद्धि होती है, ऐसा कहने का फल है कि परमश्चासौ ऋतः। परमश्चासौ ऋतः इस विग्रह में कर्मधारय समास होने पर भी परम ऋतः। तो परमश्चासौ ऋतः अत्र तृतीया समासः नास्ति, समासः तु अस्ति। तो अत्रापि वृद्धि भवेत्, परम अत्र अभीष्टं तथा नास्ति। अतः तृतीया इति सन्निवेशे कृते सति परमश्चासौ ऋतः परम ऋतः। अत्र आद्गुणा इति सूत्रेण गुण
और तथा च उरण रपरा इत्यनेन रपरत्वे कृते परमर्तः इति रूपसिद्धिः संजायते। यदि तृतीयायाः सन्निवेशः अस्मिन् वार्तिके ऋते च तृतीया समासे इति सूत्रे वयं तृतीयायाः सन्निवेशं न कुर्मश्चेत् परमर्थः इति रूपस्य या अभीष्ट सिद्धि अपेक्षते सा भवितुं नार्हति। तदर्थम् अत्र तृतीया इति पदस्य सन्निवेशः कृतः। तस्य फलं परमर्थः इत्यत्र गुण एव भवति, तत्र बाधः न संजायते। अनेन प्रकारेण अस्माकं तत्र अस्ति न प्रवत्सतर कंबल वसनार्ण दशानां मृणे। प्रवत्सतर कंबल वसनार्ण दशानां मृणे इति वार्तिकम् आगतम्। अस्य प्रवत्सतर कंबल वसनार्ण दशानां ऋणे अर्थः अस्य भवति प्रवत्सतर कंबल वसन ऋण और 10 शब्दाः कति? प्रवत्सतर कंबल वसन ऋण और 10। इन शब्दों पंच शब्दानां परे यदि ऋण शब्दम् आगच्छति तर्हि पूर्वस्मिन् यः अच् तत्स्थले वृद्धिः भवति। पूर्ववर्णे यः अच् तत्र वृद्धि भवति भविष्यति। यथा प्रऋणम् अस्ति, तो अत्र किमस्ति? प्रऋणं प्रारणम्। तो प्रऋणम् अत्र सामान्यतया आद्गुण इति सूत्रेण गुणस्य प्रवृत्ति गुणसन्धिः भविष्यति। परं तं प्रबाध्य प्रवत्सतर कंबल वसनार्ण दशानां ऋणे इति वार्तिकेन तत्र प्र इत्यत्र यः अकारः तस्य सा वृद्धि अपि रपरो भूत्वा भवति। प्रऋणं प्रारणम् इति सिद्धम्। अनेनैव प्रकारेण वत्सरऋणं वत्सरारणम् अनेनैव प्रकारेण अन्येपि प्रयोगाः भविष्यन्ति। जैसा कंबलऋणं कंबलारणं, तथैव वसनऋणं वसनारणं, ऋणऋणं ऋणारणं, दशऋणं दशारणम् अनेनैव प्रकारेण दशऋणं दशारणम् अनेन प्रकारेण एते शब्द सिद्धि अनेन प्रकारेण शब्द एते अत्र संधि विज्ञानं द्रष्टव्यम् अस्माभिः। तो प्रवत्सरं प्रारणम् इत्यस्य प्रारणं ऋण अर्थात कर्जा, वत्सरारणम् अर्थात छोटे बछड़े के लिए लिया हुआ ऋण, वत्सरारणम वत्सतरारणम वत्सतर ऋणम। तो वत्सतर ऋणम है बछड़े के लिए, वत्स के लिए, गोवत्स के लिए लिया हुआ ऋण। अनेनैव प्रकारेण कंबलारणम कंबल के लिए लिया हुआ ऋण, कंबलारणम। वसनारणम कपड़ों के लिए लिया हुआ ऋण, ऋणारणम भाई ऋण के लिए लिया हुआ ऋण। दशारणम तो देश विशेष का नाम है दशारणम। 10 ऋणानि जलानि यत्र अर्थात जहां देशों और जहां पर 10 ओर जल ही जल हो, जल प्रदेश दशारण देश टापू। इस प्रकार से अब देखिए पाणिनि की सामाजिकता को यहां हम देखें, अवलोकन करें। वत्सतरारणम, लोग बछड़े के लिए, गोवत्स के लिए लोन लिया करते थे। कितने गोपालन पर महत्व दिया है। गाय तो अपने आप में फैक्ट्री है। गौ वस्तुतः उद्योगानाम् अपि उद्योगः। परं साम्प्रतम् अस्माकं गृहे, अस्माकं ग्रामे, अस्माकं देशे गोः कियान् महत्वं भवन्तः सर्वे जानन्ति, विजानन्ति सर्वे। तत्र चिन्ता अस्माभिः करणीया।
तो वत्सतरार्णम, बछड़ों के लिए, अरे भाई कपड़ों के लिए, घर के लिए, हैं? आजकल तो भाई मतलब ऋणार्णम ही कहिए, ऋणार्णम क्या कहिए, वाहना है ना, वाहनों के लिए ऋण, वाहनार्णम होने लग गए। तो वत्स की तो कोई बात ही नहीं है। तो इस प्रकार से कोई किसी के केषामपि मनसि गोपालनस्य, यतो हि कृषि प्रधानम अस्माकं देशः, वत्स गोवत्सानां बहु महत्वम् अस्ति। परम् इदानीं सर्वमपि यानायते अस्माकं जगत्, अस्माकं देशः, तत्र गोवत्सानां तु चर्चा एव दूरे। यस्य पयः अस्माकं जीवने, अस्माकं सन्ततये सर्वविधं स्वास्थ्यप्रदं, बुद्धिप्रदं, ज्ञानप्रदं तादृक् गवामपि अस्माकं मनसि आदरः नास्ति इति महत् दौर्भाग्यम्। महर्षि पाणिनिना कथं तत्र वत्सतरार्णम् इति प्रयोगः प्रदर्शितः चिन्तयन्तु। एकस्मिन्नपि पदे अस्माकं मतिः सुमतिः भविष्यति चेत् अस्माकं जीवनं धन्यम्, अस्माकं राष्ट्रं धन्यम्, अस्माकं समाजः अपि मन्ये उत्कृष्टतमः समाजः भवितुम् अर्हति। अतः पाणिनि अनुसारं, पाणिनेः यः सन्देशः, पाणिनेः यत् चिन्तनं, तच्चिन्तनम् अस्माकं मनसि भवति चेत् वरं सुखेन ऋतः तदा एव भवितुमर्हति यदा वत्सतरार्णम् अस्माकं चिन्तनं भवेत्। परमश्चासौ ऋतः, परम तपस्वी, परमश्चासौ ऋतः, अर्थात् अत्र अस्माकं परम ऋतः, सर्वप्रकारेण सुख संपन्नः, कस्यापि तत्र लेन देन समाप्तं यस्य भवति, मुक्त रूप से परमर्थः, आनंद पूर्वक सब तरह से वो रिक्त तभी हो सकता है, निश्चिंत तभी हो सकता है जब हम अपनी प्रकृति का, अपने समाज को, जब तक हमारा पड़ोसी निश्चिंत नहीं होगा तब तक हम नहीं हो सकते हैं। जब तक हमारा राष्ट्र संपन्न नहीं होगा, राष्ट्र निश्चिंत नहीं होगा, ये भयावह बीमारियों से तब तक हम घिरे रहेंगे। तो ये बीमारी जरूरी नहीं कोई शस्त्र से ही युद्ध लड़े, बीमारी तो हमारी कभी दुर्बुद्धि से, यानी दुर्भावना से निकली हुई श्वास भी भयंकर, बहुत बड़ा विशाल विनाशकारी युद्ध से बड़ा दुष्परिणाम प्रदान कर सकती है। हमारी ये श्वास दुर्बुद्धि से, दुर्भावना से ली गई या छोड़ी गई जो श्वास है, ये भी अपने आप में भयंकर से भयंकर युद्ध जैसा परिणाम देने में समर्थ है। इसीलिए हमारे यहाँ तो ये भी धारणा है, अस्माकं एवं चिंतनमस्ति, विश्वासः प्रथा प्रचलितमस्ति, श्रूयते ज्येष्ठैः श्रेष्ठैः कि नजरें पत्थर को भी तोड़ देती। इसलिए अस्माकं चिंतनं सम्यक् भवति चेत्, समाजाय भवति चेत्, वयं अस्माकं राष्ट्रं सर्वप्रकारेण सद्भावनापूर्णं भवितुमर्हति। अनेनैव प्रकारेण अग्रे उपसर्गाणामपि बहु महत्वम् अस्ति। देखिए, उपसर्गाणां पूर्वम्, उपसर्गाणाम् इदानीं परिचिन्तनं करणीयमस्ति, तथापि तत्पूर्वमेव प्राउपसर्ग अत्र प्रदर्शितः प्रारणम्। तो अत्र पाणिनेः संकल्पना अथवा प्रक्रिया ग्रंथानां या संकल्पना या उदाहरण परंपरा सापि अद्वितीया अस्ति, अनुकरणीया। अनेनैव प्रकारेण अस्तु तावत्। पुनः श्वः वयम् अग्रे वार्तां करिष्यामः। व्याकरण सरणिः अस्माकं जीवने, अस्माकं समाजे कथं सदुपयोगाय, कथं
तच्चिन्तनाय भवितुमर्हति इत्यपि विषये वयं वार्तां करिष्यामः। अनेनैव प्रकारेण सर्वेभ्यो नमो नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।